आनंदकुच्चरवलोके देवानां सदा प्रिये कौस्त्वां पाहि जगन्मातः दीपो जमृतकितां गोमात्रेण महादीपं दर्शयामि धूपदीपां तव शुद्धां समनीयो समर्पयामि नैवेद्यम् सर्वो देवसिद्धिमेधियो यानः प्रचोदयात् सत्यन्वर्तेन प्रसञ्जामि विवरमस्तु प्रतापस्तरणे सर्वभूतं जगन्मातः नित्यं विष्णुपदे स्तुता रासंग्रहणवदत्तं गोदा गोमानस्त्रातमहसि शालीचन्द्रोक्ताद्य सर्वतं सरन्ददासभक्तं जनगाद्यष्ट नैवेद्यं प्रकृतिं गोमात्रेण महा नैवेद्यं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये समर्पयामि ताम्बूल श्रवणानन्तरं शुद्ध आचमनीयं समर्पयामि नीराजनम् ओम मंगलं लोकजननी मंगलं दुष्टमालिते मंगलं तव देवेशि सर्वदा मंगलं गुरु सम्राजं च विराजं च श्रीर्याजनो गृहे लक्ष्मी राष्ट्रस्याम खेतजा महासागो सृजामसि गोमात्रेण महानन्दकर्पूरणीराजनं दर्शयामि अन्ते शुद्ध आचमनीयं समर्पयामि नमस्करोमि माता महाराज्ञी की जय। ओम मंत्रपुष्पं नमो गोभ्यः श्रीमतेभ्यः सौरभेजेभ्यः च नमो ब्रह्मसुताभ्यः पवित्राभ्यो नमो नमः। गावो महाग्रतसन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदयनित्यं गवा मध्ये वसाम्यहम् अच्छगाव समुत्पन्ना मध्यमाने महोदधु आसामूलेदबुद्धिया तस्मै धीमहि सुन्दरा माता सर्वभूतानां गावः सर्वसुखप्रदाः बुद्धिमाकाङ्क्षिता नित्यं गावः कार्याः प्रदक्षिणा ओम रूपं देहि जयं देहि भाग्यं देहि यशष्टमे पुत्रान् देहि धनं देहि सर्वान् कामांश्च देहि मे दर्शनात् जायते पुण्यं स्पर्शनात् स्वर्गमाप्नुयात् प्रदक्षिणेन कपिलां सर्वपापैः प्रमुच्यते नमस्ते कपिले भद्रे नमस्ते लोकपावने नमस्ते प्रिये नित्ये नमस्ते सर्वदेव प्रिये नित्यं जगत्पूज्ये नमो नमः नमस्ते सुहृदे वन्द्ये नमस्ते विष्णुरूपिणी सर्वलक्ष्मी मयीकौस्तुवां नमस्कुर्यां स्थिरा भव ओम गोमात्रेण नमः प्रदक्षिण नमस्कारं समर्पयामि पुनरर्घ्यम् अत्रं पुष्पं फलं तोयं फलानि विविधानि च गृहाणार्थ्यं मया दत्तं सौरभेजे नमोस्तुते ओम गोमात्रेण नमः पुनरर्घ्यं समर्पयामि यस्य स्मृत्या जनामोक्ति तव पूजा क्रियादिशून्योनं सम्पूर्णदाय सद्य वन्दे महेश्वरी अन्तहीनं क्रियाहीनं भक्तिहीनं सरेश्वर यत्पूजितं मया देवी परिपूर्णं तदस्तुते अनेन मधुद्यौरस्तनः पिता मधुमानो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तुरः स्वादुपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागो अदाह्या लक्ष्मीः उपैतु मां देवसः कीर्तिष्टमरिणासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुद्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमुग्धिं च सर्वान् निर्मदमे गृहादु गन्धद्वारान्दुराधर्षा नित्यपुष्टाङ्गरीषणीम् ईश्वरीको सर्वभूतानां दामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि रशोदामो रूपमन्नस्य मयि श्रीश्रयता यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निशदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वाय पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः
ऋषगस्ते त्रयः पुत्राः स्वयं श्रीरेव देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी तेन सौख्यं लभाम्यहम् अश्वदागि च गोदागि धनदागि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्वाजा विगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिब वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यपद्मदलायताक्षी विश्वप्रिये नमः स्तनो पूजयामि ओम हलमुसलाद्यायुधधारण्ये नमः बाहुं पूजयामि ओम निग्रहानुग्रहदक्षाय नमः कंठं पूजयामि ओम गोलास्याय नमः मुखं पूजयामि ओम जगन्वर्धनकारणाय नमः नासिकां पूजयामि ओम भक्तानुग्रहशीलिन्ये नमः नेत्रे पूजयामि ओम इच्छाशक्तिस्वरूपिण्ये नमः कर्णं पूजयामि ओम चंद्रशेखराय नमः शरः पूजयामि ओम शुभालंकृतये नमः सर्वाण्यंगानि पूजयामि देव्ये नमः ओम मारणेशक्तिसेवितायै श्रीवाराही देव्ये नमः मारणेशक्तिसेवितायै श्रीवाराही देव्ये नमः ओम भीषणीशक्तिसेवितायै श्रीवाराही देव्ये नमः ओम भीषणेशक्तिसेवितायै श्रीवाराही देव्ये नमः ओम त्रासनेशक्तिसेवितायै श्रीवाराही देव्ये नमः ओम त्रासनेशक्तिसेवितायै श्रीवाराही देव्ये नमः ओम कंपनीशक्तिसेवितायै श्री वाराही देव्ये नमः ओम कंपनेश शक्ति सेवितायै श्री वाराही देव्ये नमः ओम आज्ञाविवर्तने शक्ति सेवितायै श्री वाराही देव्ये नमः ओम आज्ञाविवर्तने शक्ति सेवितायै श्री वाराही देव्ये नमः ओम वस्तुजातीश्वरी शक्ति सेवितायै श्री वाराही देव्ये नमः ओम सर्वसंपादनेश्वरी शक्ति सेवितायै श्री वाराही देव्ये नमः ओम षोडश शक्ति सेवितायै श्री वाराही देव्ये नमः ओम वराहवदनायै नमः ओम वाराह्यै नमः ओम वररूपिण्यै नमः ओम करुणाननाय नमः ओम गोलमुख्ये नमः ओम जगदम्बायै नमः ओम दारुण्ये नमः ओम विश्वेश्वर्ये नमः ओम शंखिन्ये नमः ओम चक्रन्ये नमः ओम खड्गशूलगदाहस्ताय नमः ओम मुसलधारिण्ये नमः ओम हरसकलादि समायुक्ताय नमः ओम भक्तानां भयप्रदाय नमः ओम इष्टार्थधारिणे नमः ओम भक्तानां भयप्रदाय नमः ओम घोराय नमः ओम महाघोराय नमः ओम महामायाय नमः ओम वार्ताल्ये नमः ओम जगदीश्वर्ये नमः ओम अन्धे नमः ओम रुन्धे नमः ओम मोहिन्ये नमः ओम स्तंभिन्ये नमः ओम देवेश्ये नमः ओम शत्रुनाशन्ये नमः ओम अष्टभुजाय नमः ओम चतुर्हस्ताय नमः ओम उन्मत्तभैरवाङ्गस्थाय नमः ओम कपिललोचनाय नमः ओम पंचम्ये नमः ओम लोकेश्ये नमः ओम नीलमणिप्रभाय नमः ओम अंजनाद्रिप्रतीकाशाय नमः ओम वराहरूढा ताम्बूलं तां महावह जातवेदो लक्ष्मीमनवगामिनी ईं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वानिन्देयं पुरुषानहो श्री वाराह्ये नमः ताम्बूलं समर्पयामि शर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनम्
श्रीर्याचनो गृहे लक्ष्मी राष्ट्रस्य यामुखे तयामास गोसृजामसि हिरण्यपात्रं मधोर्पूर्णं दधाति मदव्योसानीति एकधा ब्रह्मण उपहरति एकमेव यजमान आयुस्तेजो दधाति सम्राजं च विराजं च श्रीर्याचनो गृहे लक्ष्मी राष्ट्रस्य यामुखे तयामास गोसृजामसि सांगावरणसमेत श्रीवाराही पराम्बिकायै नमः आनंदकर्पूर दिव्यमंगलानि राजनं दर्शयामि अन्ते शुद्ध आचमनीयं समर्पयामि नमस्करोमि माता महाराज्ञी की जय ओम जातवेदसे सनवामसो ममनादि यदार्धहाद्वेदः सनः परुषरति दुर्गानि विश्वानावे वसन्तं दुरितात्यग्निः ओम श्री वाराही नमः वेदोक्त दिव्य सवर्ण मंत्र पुष्पांजलिं समर्पयामि ఎక్కడ నించిన వాళ్ళు అక్కడే ప్రదక్షిణ చేయండి జ్ఞానికాని చపాపాని జన్మాంతర్గతాని చాందాని ప్రశ్యంతి ప్రదక్షిణ దేవదే పాపో పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః త్రాహిమాన్ త్వయాదేవ శరణాగత వత్సలాని యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష మహేశ్వరి ఓం శ్రీ వార్పయామి అందరూ నమస్కారం చేసుకుని చెప్పండి రూపం దేహి జయం దేహి యశో దేహి యశో జహి पुत्रान् देहि धनं देहि सर्वान् कामांश्च देहि मे सांगवर्णसमेत श्रीवाराही पराम्बिकायै नमः प्रार्थना नमस्कारं समर्पयामि छत्रमान् चादयामि चामराभ्यां वीरयामि मृत्युन्दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि आन्दोलनारोहयामि अश्वानारोहयामि गदानारोहयामि समस्त राजोपचार देवोपचार भक्त्योपचार शुद्ध्योपचार मंत्रोपचार